रागादिरोगान् सततानुषक्तानशेषकायप्रसृतानशेषान्। औत्सुक्यमोहारतिदाञ्जघान यो पूर्ववैद्याय नमोऽस्तु तस्मै। अथात आयुष्कामीयमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। आयुः कामायमानेन धर्मार्थसुखसाधनम्। आयुर्वेदोपदेशेषु विधेयः परमादरः। ब्रह्मा स्मृत्वायुषो वेदं प्रजापतिमजिग्रहत्। सोऽश्विनौ तौ सस्राक्षं सोत्रिपुत्रादिकान् मुनीन्। तेऽग्निवेशादिकांस्ते तु पृथक् तन्त्राणि ते निरे। तेभ्योऽतिविप्रकीर्णेभ्यः प्रायः सारतरोच्चयः। क्रियतेष्टाङ्गहृदयन्नातिसङ्क्षेपविस्तरम्। कायबालघ्रहोर्ध्वाङ्गशल्यदंष्ट्राजरावृषान्। अष्टावङ्गानि तस्याहुश्चिकित्सा येषु संश्रिता। वायुः पित्तं कफश्चेति त्रयो दोषाः समासतः। विकृता विकृता देहं घन्ति ते वर्तयन्ति च। ते व्यापिनोऽपि हृन्नभ्यो रथो मध्योर्ध्वसंश्रयाः। वयोः रात्रिभुक्तानान्त्यन्तमध्यादिगाः क्रमात्। तैर्भवेद्विषमस्तीक्ष्णो मन्दश्चाग्निः समैः समः। क्रूरो मृदुर्मध्यो मध्यः स्यात्तैः समैरपि। शुक्रार्तवस्थैर्जन्मादौ विषेणेव विषक्रिमेः। तैश्च तिस्रः प्रकृतयो हीनमध्योत्तमाः पृथक्। समधातुः समस्सु श्रेष्ठा निन्द्याद्विदोषजाः। तत्र रूक्षो लघुशीतः खरः सूक्ष्मश्चलो निलः। पित्तं सस्नेहतीक्ष्णोष्णं लघुविस्रं सरन्द्रवम्। शीतो गुरुर्मन्दः श्लक्ष्णो मृत्स्नस्थिरः कफः। संसर्गः सन्निपातश्च तद्वित्रिक्षयकोपतः। रसासृङ्मांसमेदोऽस्थिमज्जशुक्राणि धातवः। सप्तदूष्यामलामूत्रश्रुत्स्वेदादयोऽपि च। वृद्धिः समानैः सर्वेषां विपरीतैर्विपर्ययः। रसास्वाद्वं ललवणतिक्तोषणकषायकाः। द्रव्यमाश्रितास्ते च यथा पूर्वं बलावहाः। तत्राद्या मारुतघ्नन्ति त्रयस्तिक्तादयः कफम्। कषायतिक्तमधुराः पित्तमन्ये तु कुर्वते। शमनं कोपनं स्वस्थहितं द्रव्यमिति त्रिधा। उष्णशीतगुणोत्कर्षात्तत्र वीर्यं द्विधा स्मृतम्। त्रिधा विपाको द्रव्यस्य स्वाद्वं लकटुकात्मकः। गुरुमन्दहिमस्निग्धष्णसान्द्रमृदुस्थिराः। गुणाः सूक्ष्मविशदा 20 स विपर्ययाः। कालार्थकर्मणां योगो हीनमिथ्यातिमात्रकः। सम्यग्योगश्च विज्ञेयो रोगारोग्यैककारणम्। रोगास्तु दोषवैषम्यं दोषसाम्यमरोगता। निजागन्तु विभागेन तत्र रोगाद्विधा स्मृताः। तेषां कायमनोभेदादधिष्ठानमपि द्विधा। रजस्तमश्च मनसो द्वौ च दोषावुदाहृतौ। दर्शनस्पर्शनप्रश्नैः परीक्षेत च रोगिणम्। रोगन्निदानप्राग्रूपलक्षणोपशयाप्तिभिः। भूमिदेहप्रभेदेन देशमाहुरिह द्विधा। जाङ्गलं वातभूयिष्ठमनूपन्तु कफोल्बणम्। साधारणं सममलं त्रिधा भूदेशमादिशेत्। क्षणादिर्व्याध्यवस्था च कालो भेषजयोगकृत्। शोधनं शमनं चेति समासादौषधं द्विधा। शरीरजानां दोषाणां क्रमेण परमौषधम्। बस्तिर्विरेको वमनं तथा तैलं घृतं मधु। धीधैर्यात्मादिविज्ञानं मनोदोषौषधं परम्। भिषग्द्रव्याण्युपस्थाता रोगीपादचतुष्टयम्। चिकित्सितस्य निर्दिष्टं प्रत्येकं तच्चतुर्गुणम्। दक्षस्तीर्थात्तशार्थो दृष्टकर्मा शुचिर्भिषक्। बहुकल्पं बहुगुणं सम्पन्नं योग्यमौषधम्। अनुरक्तः शुचिर्दक्षो बुद्धिमान् परिचारकः। आढ्यो रोगी भिषग्वश्यो ज्ञापकः सत्त्ववानपि। साध्यो साध्य इति व्याधिर्द्विधातौ तु पुनर्द्विधा। सुसाध्यः कृच्छ्रसाध्यश्च याप्यो यश्चानुपक्रमः। सर्वौषधक्षमे देहे यूनः पुंसोजितात्मनः। अमर्मगोल्पहेत्वग्ररूपरूपोऽनुपद्रवः। अतुल्यदूष्यदेशर्तु प्रकृतिः पादसम्पदी। ग्रहेष्वनुगुणेष्वेकदोषमार्गो नवः सुखः। शस्त्रादिसाधनः कृच्छ्रः सङ्करे च ततो गदः। शेषत्वादायुषो याप्यः पथ्यासाद्विपर्यये। अनुपक्रम एव स्यात् स्थितोऽत्यन्तविपर्यये। अत्सुक्यमोहारतिकृद्दृष्टरिष्टोक्षनाशनः। भिषग्भूपैद्विष्टं तेषां द्विषं द्विषम्। हीनोपकरणं व्यग्रमविधेयं गतायुषम्। चण्डं शोकातुरं भीरुं कृतघ्नं वैद्यमानिनम्। तन्त्रस्यास्य परञ्चातो वक्ष्यतेऽध्यायसङ्ग्रहः। आयुष्कामदिनर्त्वीहारोगानुत्पादनद्रवाः। अन्नज्ञानान्नसंरक्षामात्रा द्रव्यरसाश्रयाः। दोषादिज्ञानतद्भेदतच्चिकित्साद्युपक्रमाः। शुद्ध्यादिस्नेहनस्वेदरेकास्थापननावनम्। धूमगण्डूषदृक्सेकतृप्तियन्त्रकशस्त्रकम्। शिराविधिः शल्यविधिः शस्त्रक्षाराग्निकर्मिकौ। सूत्रस्थानमिमेऽध्यायास्त्रिंशत् शारीरमुच्यते। गर्भावक्रान्तितद्व्यापदङ्गमर्मविभागिकम्। विकृतिर्दूतजं षष्ठं निदानं सार्वरोगिकम्। ज्वरासृक्ष्वासयक्ष्मादिमदाद्यरशोतिसारिणाम्। मूत्राघातप्रमेहाणां विद्रध्याद्युदरस्य च। पाण्डुकुष्ठानिलार्तानां वातास्रस्य च 16। चिकित्सितं ज्वरे रक्ते कासे श्वासे च यक्ष्मणि। मदात्ययेर्षस्सु विषिद्वौ द्वौ च मूत्रिते। विद्रधौ गुल्मजठरपाण्डुशोफविसर्पिषु। कुष्ठश्वित्रानिलव्याधिवातास्रेषु चिकित्सितम्। द्वाविंशतिरिमेऽध्यायाः कल्पसिद्धिरतः परम्। कल्पोवमेर्विरेकस्य तत्सिद्धिर्बस्तिकल्पना। सिद्धिर्बस्त्यापदां षष्ठो द्रव्यकल्पः। बालोपचारे तद्व्याधौ तद्ग्रहे द्वौ च भूतगे। जन्मादेथस्मृभ्रंशे द्वौ वर्त्मसु सन्धिषु। दृक्तमो लिङ्गनाशेषु त्रयो द्वौ द्वौ च सर्वगे। कर्णनासा मुखशिरो व्रणे भङ्गे भगन्दरे। ग्रन्थ्यादौ क्षुद्ररोगेषु गुह्यरोगे पृथग्द्वयम्। विषे भुजङ्गे कीटेषु मूषकेषु रसायने। चत्वारिंशोनपत्यानामध्यायो बीजपोषणः। इत्यध्यायशतं विंशं षड्भिस्थानैरुदीरितम्। इति श्रीवैद्यपतिसिंहगुप्तसूनुवाग्भटविरचितायामष्टाङ्गहृदयसंहितायां सूत्रस्थाने आयुष्कामीयो नाम प्रथमोऽध्यायः।